णश्च निर्वाणवाचकः तयोरीशं परं ब्रह्मा गणेशं प्रणमाम्यहम् एकशब्दप्रदानार्थो दन्तश्च बलवाचकः बलं प्रधानम् सर्वस्मादेकदन्तं नमाम्यहम् दीनार्धवाचको हेश्च रम्भः पालकवाचकः पालकं दीनलोकानां हे रम्भं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनाधकः विपत् प्रणमे विघ्ननायकम् विष्णुदत्तैश्च नैवेद्यरस्य लम्बं पुरोदरम् पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णा विघ्नवारणकारणौ सम्पत्तौ ज्ञानरूपे च शूर्पकर्णं न विष्णुप्रासादं मुनिना दत्तम् यं मार्निपुष्पकं तद्गजेन्द्रमुखं कान्तं गजभक्त नमाम्यहम् गुहस्याग्रे च जातो यमानिर्भूतो हरालये वन्दे गुहाग्रजं देवम् सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्दसहितं शुभं त्रिसञ्जं यपटे नित्यं ससुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनते गणेश्वरः प्रसादेन महाज्ञानी भवे ध्रुवम् पुत्रार्थी लभते पुत्रौ भार्यार्थी कुशलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावाञ्च भवे ध्रुवम् ज्ञानार्धवाचको गश्चणश्च निर्वाणवाचकः तयोरीशं परं ब्रह्मा गणेशं प्रणमाम्यहम् एकशब्दप्रदानार्थो दन्तश्च बलवाचकः बलं प्रधानं। सर्वस्मादेकदन्तं नमाम्यहम् दीनार्धवाचको हेश्च रम्भः पालकवाचकः पालकं दीनलोकानां हे रम्भं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनाधकः विपत् प्रणमे विघ्ननायकम् विष्णुदत्तैश्च नैवेद्यरस्य लम्बं पुरोदरम् पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णा विघ्नवारणकारणौ सम्पत्तौ ज्ञानरूपे च शूर्पकर्णं न विष्णुप्रासादं मुनिना दत्तम् यं मार्निपुष्पकं तद्गजेन्द्रमुखं कान्तं गजभक्त नमाम्यहम् गुहस्याग्रे च जातो यमानिर्भूतो हरालये वन्दे गुहाग्रजं देवम् सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्दसहितं शुभं त्रिसञ्जं यपटे नित्यं ससुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनते गणेश्वरः प्रसादेन महाज्ञानी भवे ध्रुवम् पुत्रार्थी लभते पुत्रौ भार्यार्थी कुशलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावाञ्च भवे ध्रुवम् ज्ञानार्धवाचको गश्चनश्च निर्वाणवाचकः तयोरीशं परं ब्रह्मा गणेशं प्रणमाम्यहम् एकशब्दप्रदानार्धो दन्तश्च बलवाचकः बलं प्रधानं। सर्वस्मादेकदन्तं नमाम्यहम् दीनार्धवाचकोहेश्च रम्भः पालकवाचकः पालकं दीनलोकानां हे रम्भं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्कण्डनकार प्रणमे विघ्ननायकम् विष्णुदत्तैश्च नैवेद्यरस्य लम्बं पुरोदरम् पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णा विघ्नवारणकारणौ सम्पत्तौ ज्ञानरूपे च शूर्पकर्णं नमाम्यहं विष्णुप्रासादं मुनिना यं मार्निपुष्पकं तद्गजेन्द्रमुखं कान्तं गजभक्त नमाम्यहम् गुहस्याग्रे च जातो यमानिर्भूतो हरालये वन्दे गुहाग्रजं देवम् सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्दसहितं शुभं त्रिसञ्जं यपटे नित्यं ससुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनते याद्यथोरगाः गणेश्वरः प्रसादेन महाज्ञानी भवे ध्रुवम् पुत्रार्थी लभते पुत्रौ भार्यार्थी कुशलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावाञ्च भवे ध्रुवम् ज्ञानार्धवाचको गश्चनश्च निर्वाणवाचकः तयोरीशं परं ब्रह्मा गणेशं प्रणमाम्यहम् एकशब्दप्रदानार्धो दन्तश्च बलवाचकः बलं प्रधानं। सर्वस्मादेकदन्तं नमाम्यहम् दीनार्धवाचकोहेश्च रम्भः पालकवाचकः पालकं दीनलोकानां हे रम्भं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः कण्डनार्धकः विपत्कण्डनकार प्रणमे विघ्ननायकम् विष्णुदत्तैश्च नैवेद्यरस्य लम्बं पुरोदरम् पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णा विघ्नवारणकारणौ सम्पत्तौ ज्ञानरूपे च शूर्पकर्णं नमाम्यहम् विष्णुप्रासादं मुनिना दत्तं यं मार्निपुष्पकं तद्गजेन्द्रमुखं कान्तं गजभक्त्रू नमाम्यहम् गुहस्याग्रे च जातो यमानिर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्दसहितं शुभं त्रिसञ्जं यपटे नित्यं ससुखी सर्वतोजी ततो विघ्नाः पलायन्ते वैनतेयाद्यधोरगाः गणेश्वरः प्रसादेन महाज्ञानी भवे ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी कुशलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावाञ्च ध्रुवम् ज्ञानार्धवाचको गश्चनश्च निर्वाणवाचकः तयोरीशं परं ब्रह्मा गणेशं प्रणमाम्यहम् एकशब्दप्रदानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहम् दीनार्धवाचकोहेश्च रम्भः पालकवाचकः पालकं दीनलोकानाम् हे रम्बं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्कण्डनकारूतं प्रणमे विघ्ननायकम् विष्णुदत्तैश्च नैवेद्यरस्य लम्बं पुरोदरम् पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कन्ना विघ्नवारणकारणौ सम्पदौ ज्ञानरूपे च शूर्पकर्णं नमाम्यहम् विष्णुप्रासादं मुनिना दत्तं यं मार्मिपुष्पकं कांतं। कान्तं गजभक्त नमाम्यहम् गुहस्याग्रे च जातो निर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्दसहितं शुभं त्रिसञ्ज्यं यपटे नित्यम् सुखी सर्वतो ययी ततो विघ्नाः पलायन्ते वैनते याद्योरगाः गणेश्वरः प्रसादेन महाज्ञानी भवे ध्रुवम् पुत्राद्धि लभते पुत्रौ भार्यार्थी कुशलां स्त्रियं महाजडः कबीन्द्रश्च विद्यावाञ्च भवे ध्रुवम् ज्ञानार्धवाचको गश्चनश्च निर्वाणवाचकः तयोरीशं परं ब्रह्मा गणेशं प्रणमाम्यहम् एकशब्दप्रदानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मादेकदन्तं नमाम्यहम् दीनार्धवाचकोहेश्च रम्भः पालकवाचकः पालकं दीनलोकानां। हे रम्भं प्रणमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारूतम् प्रणमे विघ्ननायकम् विष्णुदत्तैश्च नैवेद्यरस्य लम्बं पुरोदरम् पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कन्ना विघ्नवारणकारण सम्पत्तौ ज्ञानरूपे च शूर्पकर्णं नमाम्यहम् विष्णुप्रासादं मुनिना दत्तं यं वाग्निपुष्पकौ तद्गजेन्द्रमुखं कान्तौ गजभक्त नमाम्यहम् गुहस्याग्रे च जातो यमानिर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्दसहितं शुभं त्रिसन्द्यं यपटे नित्यं ससुखी सर्वतो ययी ततो विघ्नाः पलायन्ते वैनते याद्यधोरगाः गणेश्वरः प्रसादेन महाज्ञानी भवे ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी कुशलां स्त्रियं महाजडः कवीन्द्रश्च विद्यावाञ्च भवे ध्रुवम् इति श्रीब्रह्मवैवर्तपुराणे गणपतिखण्डे श्रीगणेशनामाष्टकस्तोत्रं सम्पूर्णम्